सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन गुरुः शिष्येण सह गच्छन् आसीत्। मार्गे गुरुः कस्यचित् वृक्षस्य अधः स्थित्वा तथास्तु इति अवदत्। गुरुणा तथा किमर्थम् उक्तम् इति अजानन् शिष्यः गुरुम् एतस्य कारणम् अपृच्छत्। तदा गुरुः अवदत्, सः महावृक्षः स्वस्य मनोवृत्तिम् अन्यं महावृक्षं प्रति यद् अवदत् तत् मया श्रुतम्, अतः तथास्तु इति उक्तम् इति। तस्य महावृक्षस्य का मनोवृत्तिः? शिष्यः अपृच्छत्। सः महावृक्षः चिन्तयति यत् चक्रवर्ती भूत्वा भूमण्डलं परिपालनीयम् इति। तदा शिष्यः हसन् अपृच्छत्, गुरुवर्य, असम्भवम् एतत्। अत्याशा ननु तस्य अर्हता अस्ति किं चक्रवर्तित्वं प्राप्तुम्? अर्हता कुतः न स्यात् पुत्र? आजीवनं प्रतिफलापेक्षां विना फलानि ददाति सः। आश्रयं दत्वा सर्वान् प्राणिनः रक्षति अपि। एतत् सर्वं पुण्यजनकमेव ननु? तत्तु सत्यं, किन्तु वृक्षः कथं चक्रवर्ती भवितुमर्हति? भगवतः संकल्पः यदि स्यात् तर्हि लोके असाध्यं किं वा स्यात्? तस्यां रात्रौ महती वृष्टिः अभवत्। सः वृक्षः वायुना भूमौ पातितः। शिष्यः तद्दृष्ट्वा हसन् तं प्रसङ्गं विस्मृतवान्। केचन मासाः अतीताः। एकस्मिन् दिने शिष्यः धावन् गुरुम् अवदत्, गुरुवर्य, ज्ञातं किं भवता? भरतः श्रीरामचन्द्रस्य पादुकयोः पट्टाभिषेकं कृतवान् इति श्रूयते। इतः परं 14 वर्षाणि पादुके एव समग्रं साम्राज्यं पालयिष्यतः। तदा गुरुः समन्दहासम् अवदत्, वृक्षः चक्रवर्ती कथं भविष्यति इति मां पृष्टवान् आसीः ननु त्वम्? इदानीं पश्य, तत्सम्पन्नमेव। कथमेतत् समभवत् गुरुवर्य? वत्स, महावृक्षस्य काष्ठेन एव तक्षकः पादुके निर्माय रामाय दत्तवान् आसीत्। सहस्राधिकानां वर्षाणां पुण्यफलेन तपःफलेन च वृक्षः पादुके भूत्वा रामचन्द्रस्य समीपं गतः। रामः भरताय ते पादुके दत्तवान्। भरतः तयोः पादुकयोः पट्टाभिषेकं कृतवान्। एवं चक्रवर्तित्वं प्राप्तव्यम् इति वृक्षस्य इच्छा पूरिता जाता।